జై శ్రీమన్నారాయణ నేను మీ వాణి సత్యాన్ని శ్రీ విష్ణు పరివార్ ఛానల్ నుంచి మాట్లాడుతున్నానండి వెల్కమ్ టు అవర్ ఛానల్ జై శ్రీమన్నారాయణ అండి శ్రీ ఆదిత్య హృదయం ప్రార్థనా శ్లోకం సదా మండల మధ్యవర్తి నారాయణ కుండలవాన్ కిరీటి शङ्ख चक्रः ततो युद्धपरिश्रांतं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतो रनम् उपागम्या ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयम् पुण्यं सर्वशत्रुविनाशनं जया वहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतम् पूजयस्व विवस्वन्तं भास्करम् भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रोधनधक्कालो यमः सौमोह्यपाम्पतिः पितरो बसवसाध्याह्यश्विनौ मरुतो मनुः वायुर्वन्हिः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चित् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदिरुग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलस्सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्व नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय जेया भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्याय आदित्यवर्च ते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय जना देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वन्हये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे

एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम् एतत् त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वम् वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छुत्वा महातेजा नष्टशोको भवत्तदा स सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् वीर्यवान् रावणम् प्रेक्ष हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता धृतोऽभवत् అథర విరవదన్ నిరీక్ష్య రామం ముదిత మనా పరమం ప్రహృష్యమాన నిశిచరపతి సంక్షయం విదిత్వా సురగణ మధ్యగతో వచస్త్వరేతి ఇతి శ్రీ ఆదిత్య హృదయం సంపూర్ణం జై శ్రీమన్నారాయణ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి షేర్ చేయండి అలాగే సబ్స్క్రైబ్ చేసుకోండి మీ లైక్స్ మాకు చాలా ఇంపార్టెంట్ అండి మీరు కూడా లైక్ చేస్తున్నారు ధన్యవాదాలు ఉంటాను